श्रीचामुण्डेश्वरी अष्टोत्तरशतनाम स्तोत्रम्। श्रीचामुण्डा महामाया श्रीमत्सिंहासनेश्वरी श्रीविद्यावेद्यमहिमा श्रीचक्रपुरवासिनी श्रीकण्ठदयिता गौरी गिरिजा भुवनेश्वरी महाकाली महालक्ष्मी महावाणी मनोन्मनी सहस्रशीर्ष संयुक्ता सहस्रकरमण्डिता कौसुम्भवसनोपेता रत्नकञ्चुकधारिणी गणेशस्कन्दजननी जपा कुसुमभासुरा उमा कात्यायनी दुर्गा मन्त्रिणी दण्डिनी जया कराम्बुलिलखोत्पन्न नारायण दशाकृति सजामरमावाणी सदक्षिण सेविता इन्द्राक्षि बगला बाला चक्रेशि विजयाम्बिका पञ्चप्रेतासनारूढा हरित्रा कुङ्कुमप्रिया महाबला त्रिनिलया महिषासुरमर्दिनी मधुकैटभसंहर्त्री मथुरापुरनायिका कामेश्वरी योगनिद्रा भवानी चण्डिका सती चक्रराजरथारूढा सृष्टिस्थित्यन्तकारिणी अन्नपूर्णा ज्वलज्जिह्वा कालरात्रिस्वरूपिणी निशुम्भशुम्भदमनी रक्तबीजनिषूदिनी ब्राह्म्यादिमातृकारूपा शुभा षट्चक्रदेवता मूलप्रकृतिरूपार्या पार्वती परमेश्वरी बिन्दुपीठकृता वासा चन्द्रमण्डलमध्यगा चिदग्निकुण्डसम्भूता विन्ध्याचलनिवासिनी हयग्रीवागस्त्य पूज्या सूर्यचन्द्राग्निलोचना जालन्धर सुपीठस्था शिवा दाक्षायणीश्वरी नवावरण सम्पूज्या नवाक्षरमनुस्तुता नवलावण्यरूपाढ्या ज्वलत्वा त्रिंशतायुधा कामेशबद्धमाङ्गल्या चन्द्ररेखा विभूषिता चराचर जगद्रूपा नित्यक्लिन्ना पराजिता उद्यानपीठनिलया ललिता विष्णुसोदरी दंष्ट्राकरालवदना वज्रेशि बह्निवासिनी सर्वमङ्गलरूपाढ्या सच्चिदानन्दविग्रहा अष्टादशसुपीठस्था भेरुण्डा भैरवी परा रुण्डमालालसत्कण्ठा भण्डासुरविमर्दिनी पुण्डेक्षुकाण्डकोदण्डा पुष्पबाणलसत्करा शिवदूती वेदमाता शाङ्करी सिंहवाहना चतुष्षष्ट्युपचाराढ्या योगिनी गणसेविता वनदुर्गा भद्रकाली कदम्बवनवासिनी चण्डमुण्ड शिरश्चेत्री महाराज्ञी सुधामयी श्रीचक्रवर्ताटङ्का श्रीशैलभ्रमराम्बिका श्रीराजराजवरदा श्रीमत्त्रिपुरसुन्दरी। श्रीचामुण्डा महामाया श्रीमत्सिंहासनेश्वरी श्रीविद्यावेद्यमहिमा श्रीचक्रपुरवासिनी श्रीकण्ठदयिता गौरी गिरिजा भुवनेश्वरी महाकाली महालक्ष्मी महावाणी मनोन्मनी सहस्रशीर्ष संयुक्ता सहस्रकरमण्डिता कौसुम्भवसनोपेता रत्नकञ्चुकधारिणी गणेशस्कन्दजननी जपा कुसुमभासुरा उमा कात्यायनी दुर्गा मन्त्रिणी दण्डिनी जया कराम्बुलिलखोत्पन्न नारायण दशाकृति। सचामररमावाणी सर्वदक्षिणसेविता। इन्द्राक्षि बगला बाला चक्रेशि विजयाम्बिका। पञ्चप्रेतासनारूढा हरिद्रा कुङ्कुमप्रिया। महाबला त्रिनिलया महिषासुरमर्दिनी। मधुकैटभसंहर्त्री मथुरापुरनायिका। कामेश्वरी योगनिद्रा भवानी चण्डिका सती। चक्रराजरथारूढा सृष्टिस्थित्यन्तकारिणी। अन्नपूर्णा ज्वलज्जिह्वा कालरात्रिस्वरूपिणी। निशुम्भशुम्भदमनी रक्तबीजनिषूदिनी। ब्राह्म्यादिमातृकारूपा शुभा षट्चक्रदेवता। मूलप्रकृतिरूपार्या पार्वती परमेश्वरी। बिन्दुपीठकृता वासा चन्द्रमण्डलमध्यगा। चिदग्निकुण्डसम्भूता विन्ध्याचलनिवासिनी। हयग्रीवागस्त्यपूज्या सूर्यचन्द्राग्निलोचना। जालन्धरसुपीठस्था शिवा दाक्षायणीश्वरी। नवावरण सम्पूज्या नवाक्षरमनुस्तुता। नवलावण्यरूपाढ्या ज्वलत्वा त्रिंशतायुधा। कामेशबद्धमाङ्गल्या चन्द्ररेखा विभूषिता। चराचर जगद्रूपा नित्यक्लिन्ना पराजिता। ओड्याणपीठनिलया ललिता विष्णुसोदरी। दंष्ट्राकरालवदना वज्रेशि बह्निवासिनी। सर्वमङ्गलरूपाढ्या सच्चिदानन्दविग्रहा। अष्टादशसुपीठस्था भेरुण्डा भैरवी परा। रुण्डमालालसत्कण्ठा भण्डासुरविमर्दिनी। पुण्ड्रेक्षुकाण्डकोदण्डा पुष्पबाणलसत्करा। शिवदूति वेदमाता शाङ्करी सिंहवाहना। चतुष्षष्ट्युपचाराढ्या योगिनी गणसेविता। वनदुर्गा भद्रकाली कदम्बवनवासिनी। चण्डमुण्ड शिरश्चेत्री महाराज्ञी सुधामयी। श्रीचक्रवर्ताटङ्का श्रीशैलभ्रमराम्बिका। श्रीराजराजवरदा श्रीमत्त्रिपुरसुन्दरी। श्रीचामुण्डा महामाया श्रीमत्सिंहासनेश्वरी। श्रीविद्यावेद्यमहिमा श्रीचक्रपुरवासिनी। श्रीकण्ठदयिता गौरी गिरिजा भुवनेश्वरी। महाकाली महालक्ष्मी महावाणी मनोन्मनी। सहस्रशीर्ष संयुक्ता सहस्रकरमण्डिता। कौसुम्भवसनोपेता रत्नकञ्चुकधारिणी। गणेशस्कन्दजननी जपा कुसुमभासुरा। उमा कात्यायनी दुर्गा मन्त्रिणी दण्डिनी जया। कराम्बुलिनखोत्पन्न नारायण दशाकृति। सचामररमावाणी सर्वदक्षिणसेविता। इन्द्राक्षि बगला बाला चक्रेशि विजयाम्बिका। पञ्चप्रेतासनारूढा हरिद्रा कुङ्कुमप्रिया। महाबला त्रिनिलया महिषासुरमर्दिनी। मधुकैटभसंहर्त्री मथुरापुरनायिका। कामेश्वरी योगनिद्रा भवानी चण्डिका सती। चक्रराजरथारूढा सृष्टिस्थित्यन्तकारिणी। अन्नपूर्णा ज्वलज्जिह्वा कालरात्रिस्वरूपिणी। निशुम्भशुम्भदमनी रक्तबीजनिषूदिनी। ब्राह्म्यादिमातृकारूपा शुभा षट्चक्रदेवता। मूलप्रकृतिरूपार्या पार्वती परमेश्वरी। बिन्दुपीठकृता वासा चन्द्रमण्डलमध्यगा। चिदग्निकुण्डसम्भूता विन्ध्याचलनिवासिनी। हयग्रीवागस्त्यपूज्या सूर्यचन्द्राग्निलोचना। जालन्धरसुपीठस्था शिवा दाक्षायणीश्वरी। नवावरण सम्पूज्या नवाक्षरमनुस्तुता नवलावण्यरूपाढ्या ज्वलत्वा त्रिंशतायुधा कामेश बद्धमाङ्गल्या चन्द्ररेखा विभूषिता चराचर जगद्रूपा नित्यक्लिन्ना पराजिता। ओड्यानपीठनिलया ललिता विष्णु सोदरी दंष्ट्राकरालवदना वज्रेशी वह्निवासिनी सर्वमङ्गलरूपाढ्या सच्चिदानन्द विग्रहा अष्टादश सुपीठस्था भेरुण्डा भैरवी परा रुण्डमालाल सत्कण्ठा भण्डासुरविमर्दिनी पुण्डेक्षुकाण्डकोदण्डा पुष्पबाणलसत्करा शिवदूती वेदमाता शाङ्करी सिंहवाहना चतुष्षष्ट्युपचाराढ्या योगिनी गणसेविता वनदुर्गा भद्रकाली कदम्बवनवासिनी चण्डमुण्ड शिरश्चेत्री महाराज्ञी सुधामयी श्रीचक्रवर्ताटङ्का श्रीशैलभ्रमराम्बिका श्रीराजराजवरदा श्रीमत्त्रिपुरसुन्दरी। श्रीमच्चामुण्डिका देव्या नाम्नामष्टोत्तरं शतम् पठन् भक्त्या च यं देवीं सर्वान् कामानवाप्नुयात्। इति श्रीचामुण्डेश्वरी अष्टोत्तरशतनाम स्तोत्रम्।